कल्याण मंदिर मुदारमवद्यपेती भीता भय प्रदमणिंदित मंग्री पद्मं संसार सागर निमज्जित शेष जंतु पोतायमानमभिनम्य जिनेश्वरस्य यस्य स्वयं सुरगुरुर्गरिमाम्बुरोषे स्तोत्रं सुविस्तृतमतीर्ण विभिर्विधातुं तीर्थेश्वरस्य कमठस्मय धूमकेतोस् तस्याहमेष किल संस्तवनं करिष्ये सामान्यतोपितो वर्णयितुं स्वरूप मस्मादृशा कतमदीश भवन्त्यधीशा दृष्टोऽपि कौशिक शिशूरे दिवादिवान्दो रूपं प्ररूपयति किं किल धर्मरश्मे मोहक्षयादनुभवन्नपि नाथमर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत कल्पान्तवान्तपयसः प्रकटोऽपि अस्मान् मीयेत केन जलधेर्ननुरत्नराशि अभ्युदतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वदीयाम्बुराशे ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाश जाता तदेवमसमीक्षितकार्यतेयं जल्पन्ति वा निजगिरा नणुपक्षिणोऽपि आस्तामचिन्त्य महिमा जिनसंस्तवस्ते नामापि पाति भवतो जगन्ति तीव्रातपोपहतपान्तजिनान्निदागे प्रीणाति पद्मसरस सरसो निलोपि हृद्वर्तिनि त्वयि विभो शिथिली भवन्ति जन्तो क्षणेन निबिडा अपि कर्मबन्धा सद्यो भुजङ्गममया इव मध्यभाग मभ्यागते वनशिखण्डिनि चन्दनस्य मुच्यन्त एव मनुजा सहसा जिनेन्द्र रौद्रेरुपद्रवशते स्वयि वीक्षितेऽपि गोस्वामिनी स्फुरति तेजसि दृष्टमात्रे चौरेरिवाशु प्रशव प्रपलायमाने त्वं तारको जिनकतं भविनां त एव त्वामुद्वहन्ति हृदयेन यदुतरन्त यद्वा धृति सरति यज्जलमेष नून मन्तर्गतस्य मरुतस्य किलानुभाव अस्मिन् हर प्रभृतयोऽपि हतप्रभावा सोऽपि त्वया रतिपति क्षपित क्षणेन विद्यापिता हुतभुज पयसात येन पीतं न किं तदपि दुर्धरवाडवेन स्वामिन्नल्पगरिमाणमपि प्रपन्नास् त्वां जन्तव कतमहो हृदये दधाना जन्मोदधिं लघुतरन्ततिलाघवेन चिन्त्यो न हन्त महतां यदि वा प्रभाव क्रोधस्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदा वद कथं किल च कर्मचौरा क्लोशत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिन सदा परमात्मरूप मन्वेषयान्ति हृदयाम्बुजकोशदेशे पूतस्य निर्मलरुचेरिदि वा किमन्य दक्षस्य सम्भोपदं ननु कर्णिकाया ध्यानाचिनेश भवतो भविन क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तीव्रानलादुपलभावमपास्य लोके चामीकरत्वमचिरादिवधातु भेदा अन्तः सदैव जिनयस्य विभाव्यसे त्वं भव्ये कथं तदपि नाशेषे शरीरम् एतत्स्वरूपमतमद्य विवर्तिनो हि यद्विग्रहं प्रशमयान्ति महानुभावा आत्मा मनीषि विरयं त्वदभेदबुद्ध्या ध्यातो जिनेन्द्र भवति अभवत्प्रभाव पानीयमप्यमृतमित्यनुचिन्त्यमानं किं नामनो विश्विकारमपाकरोति त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्ना किं काचकामलिभिरीसितोऽपि शङ्को नो गृह्यते विविधवर्णविपर्ययेन धर्मोपदेश समवे सविधानुभावा दास्तां जनो भवति ते तरुरप्यशोक अभ्युद्गते दिनपतो समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोक चित्रं विभो कथमवां कुवृन्तमेव विश्वक्पतत्य विरला सुरपुष्पवृष्टि त्वद्गोचरे सुमनसां यदि वा मुनीश गच्छन्ति नून मद एव हि बन्धनानि स्थाने गम्भीरहृदयो दधि सम्भवाया पीयूषतां तव गिर समुदीरयन्ति पीत्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यचरामरत्वं स्वामिन् सुदूरमवनम्य समुत्पतन्तो मन्ये वदन्ति शुचय शूरचामरौघा एस्मे नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतय खलु शुद्धभावा श्याम गम्भीरगिरमुज्ज्वल हेमरत्न
सिंहासनस्तमिह भव्यशिखण्डिन स्वाम् आलोकयन्ति रभसेन नदन्तमुच्चेश चामीकराद्विशिरसीव नवाम्बुवाहम् उद्गच्छता तव शिति दुतिमण्डलेन लुप्तच्छद छविरशोकतरुर्बभूव सान्निध्यतोऽपि यदि वा तवैरितराग निरागतां व्रजति को न सचेतनोऽपि भो भो प्रमादमोदुय भजत्वमेन मागत्य निवृत्तिपरिप्रतिसार्थवाहम् एतन्निवेदयति देव जगत्त्रयाय मन्येन दन्नभिनभ सुहृदुन्दुभिस्ते उद्गोतितोषि भवता भुवनेषु नाथ तारान्वितो विदुरेऽहं विहताधिकार मुक्ताकलापकलितो लसितातपत्र व्याजात्रिता धृततनुर्ध्रवमभ्युपेत स्वेन प्रपूरित जगत्रे पिण्डितेन कान्ति प्रताप यशसा निवसञ्चयेन माणिक्य हेमरजत प्रविनिर्मितेन सालत्रेण भगवन्नभितो विभासि दिव्यस्त्रजोजिननम त्रिदशादिपाणा मुत्सृज्य रत्नरचितानपि मौलिबन्धान् पादोश्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमे सुमनसो न रमन्त एव त्वं नाथ जन्म जलधेर्विपराङ्मुकोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नान् युक्तं हि पार्थिवनिपस्य सतस्तवैव चित्रं विभो यदसि कर्म विपाकशून्य विश्वेश्वरोऽपि जनपालकदुर्गतस्वं किं वाक्षर प्रकृतिरप्यलिपिस्त्वमीश अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतु प्राग्भारसंभृतनभांसि रजांसि रोषा दुत्थापितानि कमटेन शटेन यानि छायापितैस्तवननाथ हता हताशो ग्रस्तस्त्वमीभिरयमेव परं दुरात्मा यद्गर्ज दुर्जित घनोगमदभ्रभीमं भ्रशत्तडी मुसलमांसलघोरधारं दैतेन मुक्तमत दुस्तरवारि दद्रे तेनेव तस्य जिनदुस्तरवारि कृत्यं दस्तोर्ध्वकेशविकृता कृतिमृतमण्ड प्रालम्भद्भक्त्र विनिर्वदग्नि प्रेतव्रज प्रतिभवन्तमपि ऋतोय सोऽस्याभवत् प्रतिभवं भवदुःखहेतु धन्यास्त एव भुवनाधिप एत्रिसन्द माराधयन्ति विधिवद् विदितान्यकृत्या भक्त्योलसत्पुलक्पक्ष्मलदेहदेशा पादद्वयं त्वयि वो भुवि जन्मभाज अस्मिन् पारभवारि निधो मुनीश मन्येन मे श्रवणगोचरतां गतोऽसि आकर्णिते तु तव गोत्र पवित्र मन्त्रे किं वा विपोद विपयादि किंवा विपोद विषधरि सविदं समेति जन्मान्तरेऽपि तव पादयुगं न देव मन्ये मया महितमीहितदानदक्षं तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहं मतिताशयानां नूनं न मोहति मिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि मर्माविदो विदुरयन्ति हि मामनर्था प्रोद्यत्प्रबन्धगतय कथमन्यते ते आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या जातोऽस्मि तेन जनबान्धव दुःखपात्रं यस्मात् क्रिया प्रतिफलन्ति न भावशून्या त्वं नाथ दुःखी जनवत्सल हे शरण्य कारुण्य पुण्यवसते वशिनामरेण्य भक्त्यान ते महिमेश दयां विधाय दुःखाङ्कुरोद्दलन तत्परतां विदेहि निस्संख्य सार शरणं शरणं शरण्य मासाद्य साधित रिपु प्रतितावदातं त्वत्पादपङ्कजमपि प्रणिधान्य वन्द्योऽस्मि चेत् भुवन पावनः हतोऽस्मि देवेन्द्र वन्द्य विदिताखिल वस्तुसार संसार तारक विभो भुवनादिनाथ त्रायस्व देव करुणारुदमा पुनीः सीदन्तमद्य भयदव्यसनाम्बुराशे यद्यस्ति नाथ भवदङ्घ्रि सरोरुहाणां भक्ते फलं किमपि सन्तत सञ्चिताया तन्मे त्वदेक्षरणशरण्य भूया स्वामी त्वमेव भूनेत्र भवान्तरेऽपि इत्थं समाहित धियो विधिवज्जिनेन्द्र सान्द्रोल सत्पुलकञ्चिकिताङ्गभागा त्वद्बिम्ब निर्मल मुखाम्बुजबद्धलक्षा एसंस्तं त्वय्यो रचयन्ति भव्या जननयन कुमुदचन्द्र प्रभास्वरा स्वर्गसम्पतो भुक्त्वा ते विगलितमलनिचया अचिरान् मोक्षं प्रपद्यते अचिरान् मोक्षं प्रपद्यते अचिरान् मोक्षं प्रपद्यते इति श्री कल्याण मंदिर स्तोत्रम्।